न्दोऽयम् भ्रामितम् देवि गोपरि मङ्गलगणम् मनुष्याणाम् सर्वम् पापम् दरोहदेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः श्रीगुरुचरण नमः विश्वे माधवम् दुण्डिम् दण्डपाणिम् जेदवाम् वन्दे काशिम् गुहां गङ्गाम् भवानी मणिकरणिकाम् वग्रदुण्डमहाकाय सूर्यकोटे समप्रभा निर्विघणम् मे देवा सर्वकार्येषु सर्वदा विनायकम् गुरुम् भानद ब्रह्म विष्णुर्महेश्वरा सरस्वती वृणम् यादौ सर्वकामार्द सिद्धये सिद्धिबुद्धे सहिताय स्वस्ति सूर्ये याम्यायणे णे सौम्यकोलहा शरदरितौ मासाम् मासोत्तमे मासे महामांगल्य प्रदमासे शुभे कार्तिकमासे कृष्णे वक्षे कृष्ण वक्षीया अद्यादश्या महापरवण पुण्य देश अद्या शुक्रवासराण विदाया शुभ नक्षत्रे शुभ योगे शुभ करणे शुभ चंद्रे शुभ यथा यथा राशि स्थान स्थित सुसत्सो एवं ग्रह गुणगण विशेषण विशिष्टायां लीलायां सुभमन्यो गोत्रोयम् भ्रामितम् देवि गोपरि मङ्गलगणम् मनुष्याणाम् सर्वम् पावम् दरोहदेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः श्रीगुरुचरण कमलेभ्यो नमः विश्वे सम् मानवम् दुण्डिम् दण्डपाणिम् जेदवाम् वन्दे काशिम् गुहा गङ्गा भवानी मणिकरणिकाम् भग्रदुण्डमहाकाय सूर्यकोटे समप्रभा निर्विहणम् गुरुमी देवा सर्वकार्येषु सर्वदा विनायकम् गुरुम् भानद ब्रह्मविष्णुर्महेश्वरार् शरस्वती वृणम् यादौ सर्वकामार्दसिद्धये धर्मकामार्दसिद्धये सिद्धिबुद्धे सहिताय स्वस्ते सूर्ये याम्यायणे डे सौम्यकोलः शरदरितौ मासाम् मासोत्तमे मासे महामांगल्य प्रदमासे सुभे कार्तिकमासे कृष्णे वक्षे कृष्ण वक्षीया अत्यायिकादस्या महापर्वण पुण्य दीथो अद्या शुक्रवासराण विदाया शुभ नक्षत्रे शुभ योगे शुभ करणे शुभ यथा यथा राशि स्थान स्थित सुसत्सो एवं ग्रह गुण विशेषण विशिष्टायां लीलायां सुबपुण्यदिभौ गोत्र